శ్రీమాత్రే నమః. మూక పంచశతి ఆర్యాశతకం 1వ శ్లోకం నుంచి. కారణపరచిద్రూపా కాంచీపురసీమ్ని కామపీఠగతా కాచన విహరతి కరుణా కాశ్మీరస్తబక కోమలాంగలతా కంచన కాంచీతిలకం करधृतकोदण्डबाणसृणिपाशं कठिनस्तनभरनम्रं कैवल्यानन्दकन्दमवलम्बे चिन्तितफलपरिपोषणा चिन्तामणिरेव काञ्चिनिलया मे चिरतरसुचरितसुलभा चित्तं शिशिरयतु चित्सुधाधारा कुटिलकचं कठिनकुचं कुन्दस्मितकान्तिकुङ्कुमच्छायं कुरुते विहृतिं काञ्च्यां कुलपर्वतसार्वभौम सर्वस्वं पञ्चशरशास्त्रबोधना परमाचार्येण दृष्टिपातेन काञ्चीसेम्नि कुमारी काचन मोहयति कामजेतारम् परया काञ्चीपुरया पर्वतपर्याय पीनकुचभरया परतन्त्रावयमनया पङ्कजसब्रह्मचारिलोचनया ऐश्वर्यमिन्दुमौलेः ऐकात्म्यप्रकृतिकाञ्चिमध्यगतम् ऐन्दवकिशोरशेखरमैदं पर्यं च कास्ति निगमानाम् श्रितकम्पासीमानं शिथिलितपरमशिवधैर्यमहिमानं कलये पाटलिमानं कञ्चन कञ्चुकित भुवनभूमानम् आधृतकाञ्चीनिलयाम् आद्यामारोढयौवनोटोपाम् आगमवतं सकलिकाम् आनन्दाद्वैतकन्दलीं वन्दे तुङ्गाभिरामकुचभरा शृङ्गारितमाश्रयामि काञ्चिगतं गङ्गाधरपरतन्त्रं शृङ्गाराद्वैत तन्त्रसिद्धान्तम् काञ्चीरत्नविभूषां कामपि कन्दर्पसूतिकापाङ्गीं परमां कलामुपासे परशिववामाङ्क पीठिकासीनां कम्पातीरचराणां करुणाकोरकितदृष्टिपातानां केळीवनं मनो मे केषाञ्चिद्भवतु चिद्विलासानाम् आम्रतरुमूलवसतेः आदिमपुरुषस्य नयनपीयूषम् आरब्धयौवनोत्सवमाम्नाय रहस्य मन्तरवलम्बे अधिकाञ्चि परमयोगिभिः आदिमपरपीठसीमृदृश्येन अनुबद्धं मम मानसम् अरुणिम सर्वस्वसम्प्रदायेन अङ्कितशङ्करदेहाम् अङ्कुरितो रोजकङ्कणाश्लेषैः अधिकाञ्चि नित्यतरुणीम् अद्राक्षं काञ्चिदद्भुतां बालाम् मधुरधनुषा महीधरजनुषा नन्दामि सुरभिबाणजुषा चिद्वपुषा काञ्चीपुरे केलिजुषा बन्धु जीवकान्तिमुषा
మధురస్మితేన రమతే మాంసలకుచభారమందగమనేన మధ్యే కాంచి మనో మే మనసి చ సామ్రాజ్య గర్వబీజేన ధరణిమయీం ధరణిమయీం పవనమయీం గగనదహనహోతృమయీం అంబుమయీమిందుమయీం అంబామనుకంపమాదిమామీక్షే లీనస్థితిమునిహృదయే ధ్యానస్థిమితం తపస్యదుపకంపం పీనస్తనభరమీడే మీనధ్వజతంత్రపరమతాత్పర్యం श्वेतामन्धरहसिते शातामध्ये च वाङ्मनोतीता शीतालोचनपाते स्मिताकुचसीम्नि शाश्वती माता पुरतः कदानुकरवै पुरवैरिविमर्धिपुलकिताङ्गलतां पुनतीं काञ्चीदेशं पुष्पायुधवीर्य सरसपरिपाटीं पुण्या कापि पुरन्ध्री पुङ्खितकन्दर्पसम्पदा वपुषा पुलिनचरीकम्पायाः पुरमथनं पुलकनिचुलितं कुरुते तनिमाद्वैतवलग्नं तरुणारुणसम्प्रदायतनुलेखं तटसीमनिकम्पायाः तरुणिमसर्वस्वमाद्यमद्राक्षम् पौष्टिककर्मविपाकं पौष्पशरं सविधसीं निकम्पायाः अद्राक्षमात्तयौवनमभ्युदयं किञ्चिदर्धशशिमौलेः संसितकाञ्चीदेशे सरसिजदौर्भाग्यजाग्रतुत्तंसे संविन्मये विलीये सारस्वतपुरुषकारसाम्राज्ये मोदितमधुकरविशिखं स्वादिमसमुदायसारकोदण्डम् आदृतकाञ्चीखेलनम् आदिममारुण्य वेदमाकलये उररे कृतकाञ्चीपुरीम् उपनिषदरविन्दकुहरमधुधाराम् उन्नम्रस्तनकलशीम् उत्सवलहरीमुपास्महे शम्भोः येन शिशुदीर्घलोचनं येनः परिपन्थि सन्ततं नमताम् एकाम्रनाथजीवितमेवं पददूरमेकमवलम्बे स्वयमानमुखं काञ्चीम् अयमानं कमपि देवताभेदं दयमानं वीक्ष्य मुहुर्वयमानन्दामृतं वयमानन्दामृताम्बुधौ मग्नाः कुतुकजुषि काञ्चीदेशे कुमुदतपोराशिपाकशेखरिते कुरुते जनो मनोऽयं कुलगिरिपरिभृढकुलैकमणिदीपे वीक्षे महि काञ्चीपुरे विपुलस्तनकलशगरिमपरवशितं विद्रुमसहचरदेहं विभ्रमसमवाय सारसं नाहम् कुरुविन्दगोत्रगात्रं कूलचरं कमपि नौमि कम्पायाः कूलङ्कषकुचकुम्भं कुसुमायुधवीर्यसार संरम्भम् कुट्मलितकुचकिशोरैः कुर्वाणैः काञ्चीदेशसौहार्दं कुङ्कुमशोणैर्निचितं कुशलपथं शम्भुसुकृतसंभारैः
अंकितकचेन केनचित् अंधं करणौषधेन कमलानाम् अंतःपुरेण शम्भोः अलङ्क्रिया कापि कल्प्यते काञ्च्याम् उररे करोमि सन्ततम् ऊष्मलफालेन लालितं पुंसा उपकम्पमुचितखेलनमुर्वीधरवंशसम्पदुन्मेषम् अङ्कुरितस्तनकोरकम् अङ्कालङ्कारमेकचूतपतेः आलोके महिकोमलमागमसंलापसारयादार्थ्यम् पुञ्जितकरुणमुदञ्चिता शिञ्जितमणिकाञ्चि किमपि काञ्चिपुरे मञ्जरितमृदुलहासं पिञ्जरतनुरुचि पिनाकिमूलधनम् लोलहृदयोऽस्मि शम्भोः लोचनयुगलेन लेह्यमानायां लालितपरमशिवायां लावण्यामृततरङ्गमालायाम् मधुकरसहचरचिकुरैः मदनागमसमयदीक्षितकटाक्षैः मण्डितकम्पातीरैः मङ्गलकन्दैर्ममास्तु सारूप्यम् वदनारविन्दवक्षो वामाङ्कतटीवशं वदीभूता पुरुषत्रितये त्रेधा पुरन्ध्रिरूपा त्वमेव कामाक्षी बाधाकरीं भवाब्देः आधाराद्यम्बुजेषु विचरन्तीम् आधारीकृतकाञ्चीं बोधामृतवीचिमेव विमृशामः कलयाम्यन्तःशशधरा कलयाङ्कितमौलिममलचिद्वलयाम् अलयामागमपीठी निलयां वलयाङ्कसुन्दरीमम्बाम् शर्वादिपरमसाधका गुर्वानीताय कामपीठजुषे सर्वाकृतये शोणिमगर्वाय समर्प्यते हृदयम् समयासान्ध्यमयोखैः समया बुद्ध्या सदैव शीलितया उमया काञ्चीरतया न मया लभ्येत किन्तु तादात्म्यम् जन्तोस्तव पदपूजन सन्तोषतरङ्गितस्य कामाक्षी बन्धो यदि भवति पुनः सिन्दूरम्भशुभं भ्रमीतिशिला कुण्डलिकुमारि कुटिले चण्डिचराचरसवित्रि चामुण्डे गुणिनि गुहारिणि गुह्ये गुरुमूर्ते त्वां नमामि कामाक्षी अभिदाकृतिर्भिदाकृते रचिदाकृतिरपि चिदाकृतिर्मातः अनहं तात्वमहन्ता भ्रमयसि कामाक्षि शाश्वते विश्वम् शिव शिव पश्यन्ति समं श्रीकामाक्षी कटाक्षिताः पुरुषाः विपिनं भवनममित्रं मित्रं लोष्टं च युवतिबिम्बोष्टम् कामपरिपन्थि कामिनी कामेश्वरि कामपीठमध्यगते कामदुघा भवकमले कामकले कामकोटिकामाक्षी मध्ये हृदयं मध्ये निटलं मध्ये शिरोऽपि वास्तव्यां चण्डकरशक्रकार्मुकचन्द्रसमाभां नमामि कामाक्षीम्. శ్రీమాత్రే నమః.
శ్రీమాత్రే నమః. శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే. అగజానన పద్మార్కం గజాననమహర్నిశం అనేకదంతం భక్తానాం ఏకదంతముపాస్మహే. గురుబ్రహ్మా గురుర్విష్ణు గురుదేవో మహేశ్వరః గురుః సాక్షాత్ పరబ్రహ్మ తస్మై శ్రీ గురవే నమః. వాగర్ధావివ సంపృక్తౌ వాగర్ధ ప్రతిపత్తయే జగతః పితరౌ వందే పార్వతీ పరమేశ్వరం. శృతిస్మృతిపురాణానామాలయం కరుణాలయం నమామి భగవత్పాదాశంకరం లోకశంకరం. అజ్ఞానం జాహ్నవీతీర్థం విద్యాతీర్థం వివేకినాం సర్వేషాం సుఖదం తీర్థం భారతే తీర్థమాశ్రయే. విద్యా వినయ సంపన్నం వీతరాగం వివేకినం వందే వేదాంత తత్వజ్ఞం విదుషేఖర భారతీం. కేయూరాణి నభూషయంతి పురుషం హారాన చంద్రోజ్వలా న స్నానం న విలేపనం న కుసుమం నాలంకృతా మూర్ధజా వాణ్యేకా సమలంకరోతి పురుషం యా సంస్కృతా ధార్యతే. క్షీయంతే ఖలు భూషణాని సతతం వాగ్భూషణం భూషణం. శ్రీమాత్రే నమః. సౌందర్యలహరి శ్లోకాలు. శివశక్త్యా యుక్తో యది భవతి శక్తః ప్రభవితుం న చేదేవం దేవో న ఖలు కుశలః స్పందితుమపి. అతస్త్వామారాధ్యాం హరిహరవిరించాదిభిరపి ప్రణంతుం స్తోతుం వా కథమకృత పుణ్యః ప్రభవతి. తనీయాం సంపాంసుం తవ చరణ పంకేరుహభవం విరించే సంచిన్వన్ విరచయతి లోకాన వికలం. వహత్యేనం శౌరిః కథమపి సహస్రేణ శిరసాం హరః సంక్షుద్యైనం భజతి భసితో ధూళనవిధిం. అవిద్యానామంతస్తిమిరమిహిరద్వీపనగరీ జడానాం చైతన్యస్తవకమకరందశ్రుతిఝరీ. దరిద్రాణాం చింతామణి గుణనికా జన్మజలధౌ నిమగ్నానాం దంష్ట్రా మురరిపువరాహస్య భవతి. త్వదన్యః పాణిభ్యాం అభయవరదో దైవతగణః త్వమేకా నైవాసి ప్రకటితవరాభీత్యభినయా. భయాత్రాతుం దాతుం ఫలమపి చ వాంఛాసమధికం శరణ్యే లోకానాం తవ హి చరణావేవ నిపుణౌ. హరిస్త్వామారాధ్య ప్రణతజన సౌభాగ్యజననీం పురానారీ భూత్వా పురరిపుమపేక్షోభమనయత్. స్మరోపి త్వాం నత్వా రతినయనలేహ్యేన వపుషా మునీనామప్యంతః ప్రభవతి హి మోహాయ మహతాం. ధనోపౌష్పం మౌర్వీ మధుకరమయీ పంచవిశిఖాః వసంతః సామంతో మలయమరుదాయోధనరథః. తథాప్యేకः సర్వం హిమగిరిసుతే కామపి కృపాం అపాంగాత్తే లబ్ధ్వా జగదిదమనంగో విజయతే. క్వణత్కాంచీదామా కరికలభకుంభస్తననతా
परीक्षीणा मध्ये परिणतशरच्चन्द्रवदना धनुर्बाणान् पाशं शृणिमपि दधाना करतलैः पुरस्तादास्तां नः पुरमथितुराहो पुरुषिका सुधा सिन्धोर्मध्ये सुरविटपि वाटी परिवृते मणिद्वीपे नीपो पवनवति चिन्तामणिगृहे शिवाकारे मञ्चे परमशिवपर्यङ्कनिलयां भजन्ति त्वां धन्याः कतिचन चिदानन्दलहरीम् महिं मूलाधारे कमपि मणिपुरे हुतवहं स्थितं स्वाधिष्ठाने हृदि मरुतमाकाशमुपरि मनोऽपि भ्रूमध्ये सकलमपि भित्त्वा कुलपथं सहस्रारे पद्मे सहरहसि पत्या विहरसे सुधाधारासारैः चरणयुगलान्तर्विगलितैः प्रपञ्चं सिञ्चन्ति पुनरपि रसाम्नाय महसः अवाप्य स्वां भूमिं भुजगनिभमध्युष्ठवलयं स्वमात्मानं कृत्वा स्वपिशिकुलकुण्डे कुहरिणी चतुर्भिः श्रीकण्ठैः शिवयुवतिभिः पञ्चभिरपि प्रभिन्नाभिः शम्भोः नवभिरपि मूलप्रकृतिभिः चतुश्चत्वारिंशत् वसुदलकलास्रत्रिवलया त्रिरेकाभिः सार्धं तव शरणकोणाः परिणताः त्वदीयं सौन्दर्यं तुहिनगिरिकन्ये तुलयितुं कवीन्द्राः कल्पन्ते कथमपि विरिञ्चि प्रभृतयः यदा लोकौत्सुक्यात् अमरललनायान्ति मनसा तपोभिर्दृष्पापाम् अपि गिरिशसायुज्य पदवीम् नरं वर्षीयांसं नयनविरसं नर्मसुजडं तवापाङ्गालोके पतितमनुधावन्ति शतशः गलद्वेणीबन्धाः कुचकलशविस्रस्तसिचयाः हठात् त्रुट्यत्काञ्च्यो विगलितदुकूलायुवतयः क्षितौ 55 द्विसमधिकपञ्चाशदुदके हुताशे 62 चतुरधिकपञ्चाशदनिले दिवि 32 मनसि च 64 ये मयूखास्तेषामव्युपरि तव पादाम्बुजयुगम् शरज्योत्स्ना शुद्धां शशियुतजटाजूटमकुटां वरत्रासत्राणा स्फटिकघटिका पुस्तककरां सकृन्नत्वा नत्वा कथमिव सतां सन्निदधते मधुक्षीरद्राक्षा मधुरिमधुरीणाः फणितयः कवीन्द्राणां चेतः कमलवनबालातपरुचिं भजन्ते ये सन्तः कतिचिदरुणामेव भवतीं विरिञ्चे प्रेयस्याः तरुणतरशृङ्गारलहरी गभीराभिर्वाग्भिः विदधति सतां रञ्जनममीं
सवित्रीभिर्वाचां शशिमणिशिलाभङ्गरुचिभिः वशिन्याद्याभिस्त्वां सह जननि सञ्चिन्तयति यः स कर्ता काव्यानां भवति महतां भङ्गिरुचिभिः वचोभिर्वाग्देवी वदनकमलामोदमधुरैः तनुच्छायाभिस्ते तरुणतरणिश्रीसरणिभिः दिवं सर्वामुर्वीं अरुणिमनिमग्नां स्मरति यः भवन्त्यस्यत्रस्य ध्वनहरिणशालीननयनाः सहोर्वश्यावश्याः कति कति न गीर्वाणगणिकाः मुखं बिन्दुं कृत्वा कुचयुगमधस्तस्य तदधो हरार्थं ध्यायेद्यो हरमहिषिते मन्मथकलां स सद्यः संक्षोभं नयति वनिता इत्यतिलघो त्रिलोकीमप्याशो भ्रमयति रवीन्दोस्तनयुगाम् किरन्तीमङ्गेभ्यः किरणनिकुरुम्बामृतरसं हृदि त्वामाधत्ते हिमकरशिलामूर्तिमिव यः स सर्पाणां दर्पं शमयति शकुन्ताधिप इव ज्वरप्लुष्टान् दृष्ट्या सुखयति सुधाधारशिरया तटिल्लेखा तन्वीं तपनशशिवैश्वानरमयीं निषण्णां षण्णामव्युपरि कमलानां तव कलां महापद्माटव्यां मृदितमलमायेन मनसा महान्तः पश्यन्तो दधति परमाह्लादलहरीं भवानि त्वं दासे मयि वितरदृष्टिं सकरुणाम् इति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः तदैव त्वं तस्मै दिशसि निजसायुज्यपदवीं मुकुन्द ब्रह्मेन्द्र स्फुटमकुटनीराजितपदाम् त्वया हृत्वा वामं वपुरपरितृप्तेन मनसा शरीरार्थं शम्भोः अपरमपि शङ्के हृतमभूत् यदेतत्त्वद्रूपं सकलमरुणाभं त्रिनयनं कुचाभ्यामानम्रं कुटिलशशिचूडालमकुटम् जगत्सूते धाता हरिरवतिरुद्रः क्षपयते तिरस्कुर्वन्नेतत् स्वमपि वपुरीशस्थिरयति सदा पूर्वः सर्वं तदिदमनुगृह्णाति च शिवः तवाज्ञामालम्ब्य क्षणचलितयोर्भ्रूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता ह्येते शश्वत्मुकुलिता स्थिता ह्येते शश्वत् मुकुलितकरोत्तं समकुटाः विरिञ्चिः पञ्चत्वं व्रजति हरिराप्नोति विरतिं विनाशं कीनाशो भजति धनदो याति निधनं वितन्द्री माहेन्द्री विततिरपि सम्मीलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ
जपो जल्पः शिल्पं सकलमपि मुद्राविरचना गतिः प्रादक्षिण्यक्रमणमशनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्यापर्यायः तव भवतु यन्मे विलसितम् सुधामप्यास्वाद्य प्रतिभयजरा मृत्युहरिणीं विपद्यन्ते विश्वे विधिशतमखाद्यादिविशदः कराळं यत्क्ष्वेळं कबलितवतः कालकलना न शम्भोस्तन्मूलं तव जननि ताटङ्कमहिमा किरीटं वैरिञ्चं परिहरपुरः कैटभभिदः कठोरे कोटीरे स्खलसि जहि जम्भारिमकुटम् प्रणम्रे श्वेतेषु प्रसभमुपयातस्य भवनं भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिः घृणिभिरणिमाद्याभिरभितो निषेव्ये नित्ये त्वाम् अहमिति सदा भावयति यः किमाश्चर्यं तस्या त्रिनयनसमृद्धिं तृणयतो महासंवर्ताग्निः विरचयति नीराजनविधिम् चतुष्षष्ट्या तन्त्रैः सकलमभिसन्धाय भुवनं स्थितस्तत्तत्सिद्धिप्रसवपरतन्त्रैः पशुपतिः पुनस्त्वन्निर्बन्धात् अखिलपुरुषार्थैकघटना स्वतन्त्रं ते तन्त्रं क्षितितलमवातीतरदिदम् शिवः शक्ति कामः क्षितिरथरविशीतकिरणः स्मरोऽहं सशक्रः तदनु च परामारहरयः अमेहृल्लेखाभिः तिसृभिरवसानेषु घटिताः भजन्ते वर्णास्ते तव जननि नामावयवताम् स्मरं योनिं लक्ष्मीं त्रितयमिदमादौ तव मनोः निधायैके नित्ये निरवधि महाभोगरसिकाः भजन्ति त्वां चिन्तामणिगुणनिबद्धाक्षवलयाः शिवाग्नौ जुह्वन्तः सुरभिघृतधाराहुतिशतैः शरीरं त्वं शम्भोः शशिमिहिरवक्षोरुहयुगं तवात्मानं मन्ये भगवति नवात्मानमनघम् अथ शेषः शेषीत्ययमुभयसाधारणतया स्थितः सम्बन्धो वां समरसपरानन्दपरयोः मनस्त्वं व्योमत्वं मरुदसि मरुत्सारथिरसि त्वमापस्त्वं भूमिः त्वयि परिणतायां नहि परम् त्वमेव स्वात्मानं परिणमयितुं विश्ववपुषा चिदानन्दाकारं शिवयुवति भावेन बिभृशे तवाज्ञाचक्रस्थं तपनशशिकोटिद्युतिधरं परं शम्भुं वन्दे परिमिलितपार्श्वं परचिता यमाराध्यन् भक्त्या रविशशिशुचीनामविषये निरालोके लोके निवसति हि भालोकभुवने
विशुद्धौ ते शुद्धस्फटिकविशदं व्योमजनकं शिवं सेवे देवीम् अपि शिवसमानं व्यवसितां ययोकान्त्यायान्त्याः शशिकिरणसारूप्यसरणेः विधूतान्तर्ध्वान्ता विलसति चकोरीव जगति समुन्मीलत्संवित्कमलमकरन्दैकरसिकं भजेऽहं सद्वन्द्वं किमपि महतां मानसचरं यदालापादष्टादशगुणितविद्यापरिणतिः यदा दत्ते दोषात् गुणमखिलमभ्यपयैवा तव स्वाधिष्ठाने हुतवहमधिष्ठाय निरतं तमीडे संवर्तं जननि महतीं तां च समयां यदा लोके लोकान् दहति महति क्रोधकलिते दयार्द्राया दृष्टिः शिशिरमुपचारं रचयति तटित्वन्तं शक्त्या तिमिरपरिपन्थिस्फुरणया स्फुरन्नानारत्नाभरणपरिणद्धेन्द्रधनुषं तव श्यामं मेघं कमपि मणिपूरैकशरणं निषेवे वर्षन्तं हरमिहिरतप्तं त्रिभुवनम् तवाधारे मूले सहसमयया लास्यपरया नवात्मानं मन्ये नवरसमहाताण्डवनटम् उभाभ्यामेताभ्याम् उदयविधिमुद्दिश्य दयया सनाथाभ्यां जज्ञे जनकजननीमज्जगदिदम् गतैर्माणिक्यत्वं गगनमणिभिः सान्द्रघटितं किरीटं ते हैमं हिमगिरिसुते कीर्तयति यः सनीडे यच्छायाच्छुरणशबलं चन्द्रशकलं धनुःशौनासीरं किमिति न निबध्नाति धिषणाम् धुनोतु ध्वान्तं नः तुलितदलितेन्दीवरवनं घनास्निग्धश्लक्ष्णं शिकुरनिकुरुम्बं तव शिवे यदीयं सौरभ्यं सहजमुपलब्धुं सुमनसो वसन्त्यस्मिन्मन्ये बलमथनवाटे विटपिनाम् तनोतु क्षेमं नः तव वदन सौन्दर्यलहरी परिवाहस्रोतः सरणिरिव सीमन्तसरणिः वहन्ती सिन्धूरं प्रबलकबरी भारतिमिरा द्विषां वृन्दैर्बन्दे कृतमिव नवीनार्ककिरणम् अराळैः स्वाभाव्यात् अलिकलभसस्त्रीभिरलकैः परेतन्ते वक्त्रं परिहसति पङ्केरुहरुचिं दरस्मेरे यस्मिन् दशनरुचिकिञ्जल्करुचिरे सुगन्धौ माद्यन्ते स्मरदहनचक्षुर्मधुलिहः ललाटं लावण्याद्युतिविमलमाभाति तव यत् द्वितीयं तन्मन्ये मकुटघटितं चन्द्रशकलं विपर्यासन्यासात् उभयमपि सम्भूय च मिथः सुधालेपस्योतिः परिणमतिराकाहिमकरः भ्रुवौ भुग्ने किञ्चित् भुवनभयभङ्गव्यसनिने त्वदीये नेत्राभ्यां
मधुकररुचिभ्यां धृतगुणं धनुर्मन्ये सव्ये तरकरगृहीतं रतिपतेः प्रकोष्ठे मुष्टौ च स्थगयति निगूढान्तरमुमे अहसूते सव्यं तव नयनमर्कात्मकतया त्रियामां वामं ते सृजति रजनीनायकतया तृतीया ते दृष्टिः दरदलितहेमाम्बुजरुचिः समाधत्ते सन्ध्यां दिवसनिशयोरन्तरचरीम् विशाला कल्याणी स्फुटरुचिरयोध्याकुवलयैः कृपाधाराधारा किमपि मधुरा भोगवतिका अवन्ती दृष्टिस्ते बहुनगरविस्तारविजया ध्रुवं तत्तन्नामव्यवहरणयोग्या विजयते कवीनां सन्दर्भस्तवकमकरन्दैकरसिकं कटाक्षव्याक्षेपभ्रमरकलभौ कर्णयुगलम् अमुञ्चन्तौ दृष्ट्वा तव नवरसास्वादतरलौ असूयासंसर्गात् अलिकनयनं किञ्चिदरुणम् शिवे शृङ्गारार्द्रा तदितरजने कुत्सनपरा सरोषा गङ्गायां गिरिशनयने विस्मयवती हराहिभ्यो भीता सरसिरुह सौभाग्यजननी सखेषु स्मेराते मयि जननि दृष्टिः सकरुणा गते कर्णाभ्यर्णं गरुत इव पक्ष्माणि दधति पुराम्भेत्तुश्चित्तप्रशमरसविद्रावणफले इमे नेत्रे गोत्राधरपतिकुलोत्तं सकलिके तवाकर्णाकृष्टस्मरशिरविलासं कलयतः विभक्तत्रैवर्ण्यं व्यतिकरितलीलाञ्जनतया विभाति त्वन्नेत्रात्रितयमिदमीशानदयिते पुनः स्रष्टुं देवान् द्रुहिणहरिरुद्रानुपरतान् रजसत्वं बिभ्रत् तमयिति गुणानां त्रयमिव पवित्रीकर्तुं नः पशुपतिपराधीनहृदये दयामित्रैर्नेत्रैः अरुणधवलश्यामरुचिभिः नदशोणो गङ्गा तपनतनयेति ध्रुवमयं त्रयाणां तीर्थानाम् उपनयसि संवेदमनघम् निमेषोन्मेषाभ्यां प्रलयमुदयं याति जगति तवेत्याहुः सन्तो धरणिधरराजन्यतनये त्वदुन्मेषाज्जातं जगदिदमशेषं प्रलयतः परित्रातुं शङ्के परिहृतनिमेषास्तव दृशः तवापर्णे कर्णे जपनयनपैशून्यचकिता निलीयन्ते तोये नियतमनिमेषाः शफरिकाः इयञ्च श्रीर्बद्धाच्छदपुटकवाटं कुवलयं जहाति प्रत्यूषे निशि च विघटय्य प्रविशति दृशाध्राघीयस्या दरदलितनीलोत्पलरुचा दवीयां संदीनं स्नपय कृपया मामपि शिवे अनेनायं धन्यो भवति न च ते हानिरियता
वने वा हर्म्ये वा समकरनिपातो हिमकरः अराळं ते पाली युगलमगराजन्यतनये न केशामाधत्ते कुसुमशरकोदण्डकुतुकं तिरश्चीनो यत्र श्रवणपथमुल्लङ्घ्य विलसन् अपाङ्गं व्यासङ्गो दिशति शरसन्धानधिषणाम् स्फुरद्गण्डाभोगप्रतिफलितताटङ्कयुगलं चतुश्चक्रं मन्ये तव मुखमिदं मन्मथरथं यमारुह्याद्रुह्यात्यवनिरथमर्क्येन्दुचरणं महावीरो मारः प्रमथपतये सज्जितवते सरस्वत्या सूक्तिः अमृतलहरी कौशलहरीः पिबन्त्या शर्वाणि श्रवणचुलुकाभ्यामविरलं चमत्कारश्लाघाचलितशिरसः कुण्डलगणो झणत्कारैस्तारैः प्रतिवचनमाचष्ट इव ते असौ नासावंशः तुहिनगिरिवंशध्वजपटी त्वदीयो नेदीयः फलतु फलमस्माकमुचितं वहन्त्यन्तर्मुक्ताः शिशिरकरनिःश्वासगलितं समृद्ध्यायत्तासां बहिरपि च मुक्तामणिधरः प्रकृत्या रक्तायाः तव सुदति दन्तच्छदरुचेः प्रवक्ष्ये सादृश्यं जनयतु फलं विद्रुमलता न बिम्बं तद्बिम्बप्रतिफलनरागादरुणितं तुलामध्यारोढुं कथमिव विलज्जेत कलया स्मितज्योत्स्नाजालं तव वदनचन्द्रस्य पिबतां चकोराणामासीत् अतिरसतया चञ्चुजडिमा अतस्ते शीतांशोः अमृतलहरीमाम्लरुचयः पिबन्ति स्वच्छन्दं निशि निशि भृशं काञ्जिकाधिया अविश्रान्तं पत्युः गुणगणकथाम्रेडन जपा पुष्पच्छाया तव जननि जिह्वा जयति सा यदग्रासीनायाः स्फटिकदृशदच्छच्छविमयी सरस्वत्या मूर्तिः परिणमति माणिक्यवपुषा रणे जित्वा दैत्यान् अपहृतशिरस्त्रैः कवचिभिः निवृत्तैश्चण्डांशा त्रिपुरहरनिर्माल्यविमुखैः विशाखेन्द्रोपेन्द्रैः शशिविशदकर्पूरशकला विलीयन्ते मातः तव वदनताम्बूलकबलाः विपञ्च्या गायन्ति विविधमपदानं पशुपतेः त्वयारब्धे वक्तुं चलितशिरसा साधुवचने त्वदीयैर्माधुर्यैः अपलपिततन्त्रीकलरवां निजां वीणां वाणी निचुलयति चोळेन निभृतम् कराग्रेण स्पृष्टं तुहिनगिरिणा वत्सलतया गिरीशेनोदस्तं मुहुरधरपानाकुलतया करग्राह्यं शम्भोः मुखमुखुरवृन्तं गिरिसुते कथं कारं भ्रूमः तव चुबुकमौपम्यरहितम्
भुजाश्लेषान्नित्यं पुरदमयितुः कण्टकवती तव ग्रीवाधत्ते मुखकमलनालश्रियमियं स्वतश्वेता कालागरुबहुलजम्बालमलिना मृणालीलालित्यं वहति यदधोहारलतिका गले रेखास्तिस्रो गतिगमकगीतैकनिपुणे विवाहव्यानद्धप्रगुणगुणसङ्ख्या प्रतिभुवः विराजन्ते नानाविधमधुररागाकरभुवां त्रयाणां ग्रामाणां स्थितिनियमसीमान इव ते मृणाली मृद्वीनां तव भुजलतानां चतसृणां चतुर्भिः सौन्दर्यं सरसिजभवस्तौति वदनैः नखेभ्यः सन्त्रस्यन् प्रथममथनादन्धकरिपोः चतुर्णां शीर्षाणां सममभयहस्तार्पणधिया नखानामुद्योतैः नवनलिनरागं विहसतां कराणां ते कान्तिं कथय कथयामः कथमुमे कयाचिद्वा साम्यं भजतु कलया हन्तकमलं यदि क्रीडल्लक्ष्मी चरणतललाक्षारसचणम् समं देवि स्कन्दद्विपवदनपीतं स्तनयुगं तवेदं नः खेदं हरतु सततं प्रस्नुतमुखं यदालोक्याशङ्काकुलितहृदयो हासजनकः स्वकुम्भौ हेरम्भः परिमृशति हस्तेन झटिति अमूते वक्षोजौ अमृतरसमाणिक्यकुतुपौ न सन्देहस्पन्दो नगपतिपताके मनसि नः पिबन्तौ तौ यस्मात् अविधितवधूसङ्गरसिकौ कुमारावद्यापि द्विरदवदनक्रौञ्चदलनौ वहत्यम्बस्तम्बे रमदनुजकुम्भप्रकृतिभिः समारब्धां मुक्तामणिभिरमलां हारलतिकां कुचाभोगो बिम्बाधररुचिभिरन्तश्यबलितां प्रतापं व्यामिश्रां पुरदमयितुः कीर्तिमिव ते तव स्तन्यं मन्ये धरणिधरकन्ये हृदयतः वयः पारावारः परिवहति सारस्वतमिव दयावत्या दत्तं द्रविडशिशुरास्वाद्य तव यत् कवीनां प्रौढानाम् अजनिकमनीयः कवयिता हरक्रोधज्वालावलिभिरवलीढेन वपुषा गभीरे तेनाभि सरसि कृतसङ्गो मनसि जः समुत्तस्थौ तस्मात् अचलतनये धूमलतिका जनस्तां जानीते तव जननि रोमावलिरिति यदेतत् कालिन्दी तनुतरतरङ्गाकृतिशिवे कृशे मध्ये किञ्चित् जननि तव यद्भाति सुधियां विमर्दादन्योन्यं कुचकलशयोरन्तरगतं तनूभूतं व्योमा प्रविशदिवनाभिं कुहरिणीम् स्थिरो गङ्गावर्तः स्तनमुकुलरोमावलिलता कलावालं कुण्डं कुसुमशरतेजोहुतभुजः रतिर्लीलागारं
किमपि तव नाभिर्गिरिसुते बिलद्वारं सिद्धेः गिरिशनयनानां विजयते निसर्गक्षीणस्य स्तनतटभरेण क्लमजुषो न मन्मूर्तिर्नारी तिलकशनकैस्तृट्यत इव चिरन्ते मध्यस्य त्रुटिततटिनी तीरतरुणा समावस्थास्थेम्नो भवतु कुशलं शैलतनये कुचौ सद्यः स्विद्यात्थटघटितकूर्पासभिदुरौ कषन्तौ दोर्मूले कनककलशाभौ कलयता तव त्रातुं भङ्गात् अलमिति वलग्नं तनुभुवा त्रिधानद्दं देवी त्रिवलिलवली वल्लिभिरिवा गुरुत्वं विस्तारं क्षितिधरपतिः पार्वती निजात् नितम्बादाच्छिद्या त्वयि हरणरूपेण निदधे अतस्ते विस्तीर्णो गुरुरयमशेषां वसुमतीं नितम्बा प्राग्भारः स्थगयति लघुत्वं नयति च करेन्द्राणां शुण्डान् कनककदलीकाण्डपटलीम् उभाभ्यामोरुभ्याम् उभयमपि निर्जित्य भवति सुवृत्ताभ्यां पत्युः प्रणतिकठिनाभ्यां गिरिसुते विधिज्ञे जानुभ्यां विबुधकरिकुम्भद्वयमसि पराजेतुं रुद्रं द्विगुणशरगर्भौ गिरिसुते निषङ्गौ जङ्घेते विषमविशिखो बाढमकृता यदग्रे दृश्यन्ते दशशरफलाः पादयुगली नखाग्रच्छद्मानः सुरमकुटशाणैकनिशिताः श्रुतीनां मूर्धानो दधति तव यौ शेखरतया ममाप्येतौ मातः शिरसि दयया धेहि चरणौ ययोपाद्यं पाथः पशुपतिजटाजूटतटिनी ययोर्लाक्षा लक्ष्मीः अरुणहरिचूडामणिरुचिः नमो वाकं ब्रूमो नयनरमणीयाय पदयोः तवास्मै द्वन्द्वाय स्फुटरुचिरसालक्तकवते असूयत्यत्यन्तं यदभिहननाय स्पृहयते पशूनामीशानः प्रमदवनकङ्केलितरवे मृषा कृत्वा गोत्रास्खलनमथ वैलक्ष्यनमितं ललाटे भर्तारं चरणकमले ताडयति ते चिरादन्तशल्यं दहनकृतमुन्मूलितवता तुलाकोटिक्वाणैः किलिकिलितमीशानरिपुणा हिमानि हन्तव्यं हिमगिरिनिवासैकचतुरौ निशायां निद्राणं निशिचरमभागे च विशदौ वरं लक्ष्मीपात्रं श्रियमतिसृजन्तौ समयिनां सरोजं त्वत्पादौ जननि जयतश्चित्रमिह किम् पदं ते कीर्तीनां प्रपदमपदं देवि विपदां कथं नीतं सद्भिः कठिनकमठीकर्परतुलां कथं वा बाहुभ्याम् उपयमनकाले पुरभिदा यदादायन्यस्तं दृशति दयमानेन मनसा नखैर्नाकस्त्रीणां
करकमलसङ्कोचशशिभिः तरूणां दिव्यानां हसत इव ते चण्डिचरणौ फलानि स्वस्तेभ्यः किसलयकराग्रेण ददतां दरिद्रेभ्यो भद्रां श्रियमनिशमह्नाय ददतौ ददाने दीनेभ्यः श्रियमनिशमाशानुसदृशीम् अमन्दं सौन्दर्यप्रकरमकरन्दं विकिरति तवास्मिन् मन्दारास्तभकसुभगे यातु चरणे निमज्जन्मज्जीवः करणचरणः षट्चरणताम् पदन्यासक्रीडा परिचयमिवारब्धु मनसः स्खलन्तस्ते खेलं भवनकलहं सा न जहति अतस्तेषां शिक्षां सुभगमणिमञ्जीररणिता छलादा चक्षाणं चरणकमलं चारुचरिते गतास्ते मञ्चत्वं द्रुहिणहरिरुद्रेश्वरभृतः शिवः स्वच्छच्छाया घटितकपटप्रच्छदपटः त्वदीयानां भासां प्रतिफलनरागारुणतया शरीरे शृङ्गारो रस इव दृशां दोग्धिकुतुकम् अराळाकेशेषु प्रकृतिसरला मन्दहसिते शिरीषाभाचित्ते दृशदुपलशोभाकुचतटे भृशं तन्वी मध्ये पृथुरुरसिजारोहविषये जगत्रातुं शम्भोः जयति करुणा काचिदरुणा कलङ्कः कस्तूरी रजनिकरबिम्बं जलमयं कलाभिः कर्पूरैः मरकतकरण्डं निबिडितम् अतस्त्वद्भोगेन प्रतिदिनमिदं रिक्तकुहरं विनिर्भूयो भूयो निबिडयति नूनं तव कृते पुरारातेरन्तः पुरमसि ततस्त्वच्छरणयोः सपर्यामर्यादा तरलकरणानामसुलभा तथा ह्येते नीताः शतमखमुखाः सिद्धिमतुलां तव द्वारोपान्तस्थितिभिरणिमाद्याभिरमराः कलत्रं वैधात्रं कति कति भजन्ते न कवयः श्रियो देव्या को वा न भवति पतिः कैरपि धनैः महादेवं हित्वा तव सति सती नाम चरमे कुचाभ्यामासङ्गः कुरवकतरोरप्यसुलभः गिरामाहुर्देवीं द्रुहिणगृहिणीमागमविदो हरेः पत्नीं पद्मां हरसहचरीमद्रितनयां तुरीया कापि त्वं दुरधिगमनिस्सीममहिमा महामाया विश्वं भ्रमयसि परब्रह्ममहिषी कदा काले मातः कथय कलितालक्तकरसं पिबेयं विद्यार्थी तव चरणनिर्णेजनजलं प्रकृत्या मूकानाम् अपि च कविताकारणतया कदा धत्ते वाणी मुखकमलताम्बूलरसताम् सरस्वत्या लक्ष्म्या विधिहरिसपत्नो विहरते रतेः पातिव्रत्यं शिथिलयति रम्येण वपुषा
चिरञ्जीवन्नेव क्षिपितपशुपाशव्यतिकरः परानन्दाभिज्ञं रसयति रसं त्वद्भजनवान् प्रदीपज्वालाभिः दिवसकरनीराजनविधिः सुधासूतेश्चन्द्रोपलजललवैरर्घ्यरचना स्वकीयैरम्भोभिः सलिलनिधिसौहित्यकरणं त्वदीयाभिर्वाग्भिः तव जननि वाचां स्तुतिरियं त्वदीयाभिर्वाग्भिः तव जननि वाचां स्तुतिरियं त्वदीयाभिर्वाग्भिः तव जननि वाचां स्तुतिरियम् इति श्रीमच्छङ्कराचार्यविरचितसौन्दर्यलहरी सम्पूर्णम्। यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देवनारायणि नमोऽस्तु ते। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। श्रीमन्नारायणायेति समर्पयामि।